सो अहमेव प्रथमश्लोकं वदामि। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। ऋषभ द्वितीयं श्लोकं वदति वा? संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। मणिकण्ठ तृतीयं श्लोकम्। संस्कृतस्य कृते जीवन संस्कृतस्य कृते यजन आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम्। अभिराम चतुर्थं श्लोकम्। सर्वं समाजं च पवित्रां संस्कृतिं तथा संरक्षणं कुर्याम विश्वं शान्तिसमन्वितम्। सम्यक्। तर्हि तत्र वयं किं कुर्मः? अद्यापि तत्र किञ्चित् मेबि वैफै आसीत् इति चिन्तयामि गतं। सो तत्र अयोध्यायां रेकार्डिङ्ग् रेकार्डिङ्ग् न किं वदामि प्राणप्रतिष्ठापनकार्यक्रमः भवति। सो तदर्थमेव वयं किं कुर्मः, तदनुगुणम् अत्र आरम्भे सम्भाषणवाक्यानि सम्भाषणं कुर्मः इति किल, अभ्यासः भवतु इति। तर्हि तत्र भवन्तः यत् जानन्ति राममन्दिरविषये, रामायणविषये तु रामायणस्य कथा इत्यादिकं गतसप्ताहे वयं कृतवन्तः। इदानीम् अयोध्यायां राममन्दिरं, तत्र प्राणप्रतिष्ठापनकार्यक्रमः भारते सर्वत्र, न केवलं भारते अन्यत्रापि उत्सवस्य वातावरणम् इत्यादिकं तद् अधिकृत्य वाक्यानि वदामः, अस्तु वा? एनिथिङ्ग् रिलेटेड् टु the Rama Mandir, that major happening that's happening in India right now, in Ayodhya. तद अनुगुणं वयं वाक्यानि वदामः, अस्तु वा? तर्हि के आरम्भं कुर्वन्ति? मणिकण्ठ, भवान् वदति वा? किमपि वाक्यं मनसि यदा आगच्छति तद्। राममन्दिरे रामलाल मूर्ति अस्ति। मूर्ति भवति, अधुना नास्ति, सत्यम्, in a way it's there now. प्राणप्रतिष्ठापनम् अस्तु, मूर्तिः अस्ति, अस्तु, उत्तमं। ऋषभ? How do you say build, as in like to build? अहं गतसप्ताहे उक्तवान् किल, निर्माति इत्युक्ते सः निर्माति, सः निर्माणं करोति इति। सो तत्र अहं प्रायः पूर्वम् उक्तवान् आसम्, करोति इति क्रियापदमस्ति किल, तत् क्रियापदम् एकरीत्या विशेषं क्रियापदं। तेन किं भवति, यथा भवन्तः अपि आङ्ग्लभाषया डू इति वदन्ति। फॉर एग्जांपल, ही डस् पेंटिंग इति, ही पेंट्स, सः वर्णं लेपयति, सः वर्णलेपनं करोति। ही पेंट्स, तत्र तु पेंट इत्येव क्रियापदं भवति। तेन भवन्तः किं वदन्ति, संस्कृतेन किं वदामः, सः वर्णं लेपयति, वर्णं लेपयति, तत्र उदाहरणं। यदि तत्र लेपयति इति क्रियापदं न जानाति, किं करणीयम्? आङ्ग्लभाषा किं वदन्ति, ही डस् पेंटिंग, तत्र डू इति तत्र यत् क्रियापदं डू डस् इत्यादिकं, तस्य प्रयोगं कृत्वा भवन्तः किं कुर्वन्ति, पेंट इति क्रियापदं यदस्ति
तद् भवन्तः जरण्ड् कुर्वन्ति किल, JERRUND जरण्ड्। हा तथैव संस्कृतेनापि करोति इति क्रियापदं भवति, तेन सह वर्णलेपनं करोति इति भवति तत्र। मीन् gerund is different, जानामि। I just wanted to give an idea, यथा करोति इति क्रियापदं तेन सह वयं वाक्यं रचयितुं शक्नुमः, समानं वाक्यं। सः वर्णं लेपयति अथवा सः वर्णलेपनं करोति इति। तथैव निर्माति, सः भवनं निर्माति, सः भवनस्य निर्माणं करोति, अस्तु वा? हा, तत्र पुनः तत्र प्रश्नः आगच्छति। अहं तु किम् उक्तवान्, सः वर्णं लेपयति, तत्र वर्णमिति का विभक्तिः? द्वितीया विभक्ति, कर्मपदं। लेपयति, कः लेपयति? सः लेपयति। सः किं लेपयति? सः वर्णं लेपयति इति। सः इति प्रथमा विभक्तिः, वर्णम् इति अकारान्तपुल्लिङ्गः, द्वितीया विभक्तिः तत्र कर्मपदं, लेपयति क्रियापदं। परन्तु यदि करोति इति योजयामः तेन किं भवतु? अहं किम् उक्तवान्, सः वर्णलेपनम्, एकमेव पदं, वर्णलेपनं करोति, अथवा सः वर्णस्य लेपनं करोति। तेन किं जातं? वर्णलेपनमिति यत् अस्ति स्प्लिट् कृतवान्, वर्णस्य लेपनं करोति इति। सो एकरीत्या वाक्यत्रयमपि समानं, सः वर्णं लेपयति, सः वर्णलेपनं करोति, सः वर्णस्य लेपनं करोति इति। तथैव निर्माति, सः भवनं निर्माति, भवनं किमपि बिल्डिंग, भवनं निर्माति, सः भवन निर्माणं करोति, यथा वर्णलेपनं, जस्ट वन सिंगल वर्ड, भवन निर्माणं करोति, अथवा सः भवनस्य निर्माणं करोति। अवगतम्? ऋषभ। उत्तर प्रदेश राज्ये जनाः राममन्दिरं निर्मान्ति, जनाः बहुवचने अस्ति, निर्मान्ति। सम्यक्। अभिनव 500 अनन्तरं राममन्दिरं भविष्यति। पुनः राममन्दिरं भविष्यति। सम्यक्। मणिकण्ठ। पार्टी इत्युक्ते किम्? पार्टी like BJP, like Congress party. पक्षः कांग्रेसपक्षस्य राहुल गांधी राममन्दिरं न रोचते। सो पुनः वयं पूर्वं किं चिन्तितवन्तः, ददाति इति क्रियापदं। यदा ददाति इति क्रियापदं भवति, यः दानं प्राप्नोति अथवा यस्मै वयं दानं दद्मः, तत् सूचकं पदं चतुर्थी विभक्तौ भवति इति उक्तवन्तः किल। उदाहरणं, गोविन्दः ददाति, गोविन्दः पुस्तकं ददाति, गोविन्दः अभिरामाय पुस्तकं ददाति। अभिरामाय इति तत्र यः सः दानं प्राप्नोति किल, सः स्वीकरोति, तत् सूचकं पदम् अभिराम इति, तद् पदं चतुर्थी विभक्ति तत् सूचकं पदं चतुर्थी विभक्तौ भवेत्। उदाहरणं, मधुरं। श्रूयते वा इदानीं? मम इंटरनेट पुनः गतमासीत्। श्रूयते वा इदानीं? आम् आम् आम्। तत्र गच्छति आगच्छति तत्।
तदेव कारणं वा? न एतत् कम्प्यूटर् सम्यक् परन्तु इट्स् गोयिङ्ग् बेक् अण्ड् फोर्त्। श्रूयते वा इदानीं? न श्रूयते। हा, इदानीं श्रूयते। मणिकण्ठ श्रूयते वा? आम्। सो फ्रीज़् आसीत् किल मध्ये? आम्। अस्तु, इदानीम् अस्ति, पश्यामः। हा, पुनः यथा ददाति तथा रोचते इति क्रियापदं, तत्रापि चतुर्थी विभक्ति। रोचते, किं रोचते? मधुरं रोचते। मधुरं कस्मै रोचते? मधुरं गोविन्दाय रोचते इति भवति। मधुरं गोविन्दाय रोचते। सो किं रोचते? मधुरं रोचते। मधुरं कस्मै रोचते? मधुरं गोविन्दाय रोचते। तथा अस्तु वा मणिकण्ठ? आम् आम्। सो पार्टी इत्युक्ते किं पुनः? पक्ष कांग्रेस पक्षाय राममन्दिरं न रोचते। हाँ, अथवा राममन्दिर निर्माणं न रोचते। mean they are against probably, I mean we're not sure about Rama Mandiram. They're basically against this particular Rama Mandiram. So Congress पक्षस्य नेतारः नेतृभ्यः, किमर्थं नेता इति ऋकारान्तः शब्दः, ऋकारान्तः पुल्लिङ्गः, नेतृशब्दः, नेता नेतारौ नेतारः। तत्र चतुर्थी विभक्ति रूपं किं भवति तत्र? जानन्ति भवन्तः? नो, नेत्राय इति अकारान्त नपुंसकलिङ्ग नेत्रशब्दः, तद्भिन्नम्। अत्र तु ऋकारान्तः ऋ, नेतृ, नेता नेतारौ नेतारः। जानन्ति भवन्तः? वयं पठितवन्तः पूर्वम्। अस्तु, हिंट ददामि। On May 12th, Sunday, the Dvitiya Sunday in May, in what happens in America? Second Sunday in May. Matrudinam. So tatra kim vadamah? Matre namaha iti vadamah. No. Tatra नेत्रे नेता नेत्रे नेत्रे नेतृभ्यां नेतृभ्यः इति भवति। सो कांग्रेस पक्ष नेतृभ्यः अयोध्या मंदिर निर्माणं न रोचते। अवगतम्? अस्तु, ऋषभ? मन्दिरस्य स्थलस्य नाम रामभूमिः। राम जन्मभूमि तीर्थक्षेत्रम्। तो पूर्ण नाम किमस्ति? श्री राम जन्मभूमि तीर्थक्षेत्रम् इति इदानीं तस्य नाम। That is the name of that place now. अभिराम? भवान् अत्र आगच्छतु, तेन शृण्वन्तु। इदानीम् उक्त्वा गच्छतु, अनन्तरम् आनयतु। तत् उक्त्वा गच्छतु, because they want to hear. मन्दिराय बहवः जनाः आगच्छन्ति। सो तत्र आगच्छन्ति इति भवति, सत्यं। भवान् मन्दिराय इति चतुर्थी विभक्ति उक्तवान् किल? इट्स् ओके हियर्। किमर्थम् इत्युक्ते यदा गच्छति इति क्रियापदं भवति, गति क्रिया भवति, तत्र द्वितीया विभक्तिः अथवा चतुर्थी विभक्ति द्वयमपि शुद्धं तत्र। सो इन् दट् सेन्स् यु आर् ओके। उदाहरणं, रामः गच्छति। रामः कुत्र गच्छति? रामः वनं गच्छति, अथवा रामः वनाय गच्छति, द्वयमपि शुद्धं।
मन्दिराय गच्छति सम्यक् एव, परन्तु मन्दिरं गच्छन्ति इति सामान्यं सम्यक् भवति। अस्तु, अनेके जनाः अथवा बहवः जनाः मन्दिरं गच्छन्ति। अस्तु, मणिकण्ठ, so did you guys write down that one? When gatikriya bhavati tatra कर्मपदम् अथवा सम्प्रदानकारकम् इत्युक्ते चतुर्थीविभक्त्यन्तं पदं द्वयमपि शुद्धम्। उदाहरणं रामः वनं गच्छति, रामः वनाय गच्छति, both are correct. अस्तु। बाबरी मस्जिदस्य उपरि जनाः अयोध्या राममन्दिरस्य निर्माणं कुर्वन्ति। वाक्यं सम्यक् अस्ति, परन्तु तत्र कथनं सम्यक् नास्ति। किमर्थम् इत्युक्ते भवान् तथा वदति, जनाः चिन्तयन्ति बाबरी मस्जिद् आसीत्, तदेव मूलं, तस्य उपरि राममन्दिरम् इति। तथा नास्ति किल, पूर्वं राममन्दिरम् आसीत् तत्र, तद् विध्वंसनं कृत्वा मुघल् जनाः तत्र बाबरी मस्जिद् तस्य निर्माणं कर्तुम् आरब्धवन्तः आसन्। अनन्तरं तत्र 500 वर्षाणि यथा अभिरामः उक्तवान् तदेव अभवत्। अनन्तरमेव केचन जनाः तत्र गतवन्तः, एवं तत्र क्राउड् मेण्टालिटि कदाचित् भवति किल, तेन तस्य ध्वंसनं कृतवन्तः। परन्तु तत्पूर्वं मुघल् जनाः तत् मन्दिरं पातितवन्तः आसन्। वयं न जानीमः एकं राममन्दिरम् आसीत् 15 वर्षे। न तत्र तदर्थमेव तत्र उदाहरणं न्यायालये तद् बहु कालं यावत् तद् गतं, केस् इति वदामः किल, दट् सिविल् केस्। तत्र पुरातत्व इति आर्कियालजिकल् एविडेन्स् इत्यादिकं दर्शयित्वा तस्मिन् स्थाने तत्र पूर्वं मन्दिरम् आसीत्, तत् मन्दिरं तस्य विनाशं कृत्वा बाबरी मस्जिद् तत्र निर्मितमासीत् इति एते जनाः एविडेन्स् सहितं प्रूव् कृतवन्तः। तदनुगुणमेव भारते सुप्रीं कोर्ट् तत्र उच्चन्यायालयः अस्तु यत् एविडेन्स् भवन्तः दर्शितवन्तः अथवा सूचितवन्तः तद् वयं परिशीलितवन्तः, तदनुगुणम् अत्र राममन्दिरं पूर्वम् आसीत् इति ते अङ्गीकृतवन्तः सन्ति बेस्ड् अपान् दट् एविडेन्स्। तत्र अस्तु, परन्तु किमस्ति, एकक्षणम्, अत्र किमस्ति, सत्यम्, उदाहरणं वयम् अधुना इण्टर्नेट् पश्यामः, सोशियल् मीडिया भवतु अथवा पाश्चिमात्य वेस्टर्न् प्रेस्, इण्डियन् वेस्टर्न् प्रेस् किं, भारते अपि इण्डियन् प्रेस् अपि वयं पश्यामश्चेत् तत्र यथा कोऽपि विषयः भवति तन्निमित्तं पक्षद्वयं भवति किल, ओ अस्ति नास्ति इत्यादिकं तद् कर्तुं बहु जनाः सन्ति। परन्तु ते तत्र यत् फैक्ट् इति वदामः, वास्तविकम् इति वदामः, यद् वास्तविकम् अस्ति तद् न अङ्गीकुर्वन्ति, तदनुगुणम् अन्यत् किमपि ते योजयन्तः भवन्ति। तथा यत्किमपि उदाहरणम् एकानमिस्ट् किं तद् एकनामिक् टैम्स् इति अस्ति, अनन्तरं न्यूयार्क् टैम्स् भवतु, यत्किमपि एव, इन्फैक्ट् इट्स् आल्मोस्ट् लैक् if they were to be something called a plagiarism in newspaper reporting, you could have brought all these people under plagiarism. किमर्थं समानमेव ते सर्वत्र सूचयन्ति. Just take the same thing and show it. तथा भवतु नाम. सर्व newspapers
असत्यं उक्तवान्? हाँ, असत्यमेव वदन्ति। तत्र किम् अस्ति, either that or they are not giving the full picture तत्र। इदानीं उदाहरणम् अत्र सत्यम्, अत्रापि अमेरिका देशे अपि यः कोऽपि विषयः भवतु सुप्रीं कोर्ट् प्रति गच्छति, सुप्रीं कोर्ट् जनाः किमपि वदन्ति एवं भवतु इतः परम् इति इत्युक्ते, परन्तु तद् अस्माभिः अङ्गीकरणीयं किल। यद्यपि वयं न इच्छामः अथवा वयं चिन्तयामः ओ किमर्थं सुप्रीं कोर्ट् जनाः एवं चिन्तितवन्तः, अन्यथा अस्ति किल इत्यादिकं, परन्तु अन्ततो गत्वा somebody has to say yes or no किल, and that happens to be in the hands of the Supreme Court तत्र। इदानीं भारते तथा अभवत्, तस्य अङ्गीकारः करणीयः किल। अन्येषु विषयेषु ते तस्य अङ्गीकारं कुर्वन्ति, in other cases that it has gone their way, they think that Supreme Court has done the good job, and in this particular case they चिन्तयन्ति ओ ते सम्यक् जड्ज्मेण्ट् न दत्तवन्तः इति, चूस् and पिक् and चूस् इव भवति, तथा नास्ति किल। भवतु किमपि भवतु, परन्तु तत्र भारत सर्वकारेण तस्मिन् समये यत् आवश्यकं तत् सर्वं प्रदर्शितं, सूचितं, तदनुगुणं 2019 जुलै मासे वा आगस्ट् मासे वा कदा इति न स्मरामि, भारत सर्वोच्च न्यायालयेन अक्टोबर् मासे इति चिन्तयामि एवम् इति तत्र निर्णयः सूचितः। सो तदनुगुणमेव इदानीं राममन्दिरस्य निर्माणं प्रवर्तते। भवतु नाम वयं वाक्यानि वदामः, किमर्थमित्युक्ते तत्र गच्छामश्चेत् प्रोस् अण्ड् कान्स् भवन्ति, अस्माकं समयः तावान् नास्ति इदानीम्। मणिकण्ठ अस्तु वाक्यं बाबरी मस्जिदस्य उपरि जनाः अयोध्या राममन्दिरस्य निर्माणं कुर्वन्ति। टेम्पररी वर्क् ममापि तथैव वदति। अस्तु पश्यामः। श्रूयते वा इदानीम्? अस्तु वदतु, भवान् वाक्यं वदतु, यत्किमपि वाक्यं वक्तुम् इच्छति तद् वदतु। अस्तु बाबरी मस्जिदस्य राममन्दिरस्य उपरि बाबरी मस्जिद् अस्य निर्माणं कृतवन्तः जनाः कृतवन्तः। अस्तु ऋषभ 2020 वर्षे जनाः मन्दिरं निर्मितवन्तः। 2020 मध्ये न 2020 मध्ये निर्माणं कर्तुम् आरब्धवन्तः। 2020 वर्षे जनाः मन्दिरं निर्माणं कर्तुम् आरब्धवन्तः। निर्माणं कर्तुम् अथवा निर्मातुम् इति निर्मातुं। हा, तत्र निर्माति इति अस्ति किल, तत्र निर् इति उपसर्गः, निर् इति, माति इति क्रियापदं, माने तत्र। सो तत्र तथा भवति। प्रायः माङ् इति स्यात्, अहं वदामि अनन्तरं।
इत्युक्ते तत्र निर्माति इत्युक्ते निर्माणं करोति इत्युक्ते किमपि भवति तस्य एवं क्रिएट्स् इति अर्थः तत् निर्माति। अभिराम अमेरिका देशे बहवः भारतीयजनाः अपि सेलिब्रेट् कुर्वन्ति इति वदतु। सेलिब्रेट् कुर्वन्ति उत्सवरूपेण आचरन्ति। उत्सवरूपेण आचरन्ति। सो आचरन्ति आचरति इति। सो चरति इति क्रियापदं जानन्ति भवन्तः? चरति, अत्र चरति तत्र चरति, चर चर इति क्रिया धातुः। तत्र अकर्मकधातुः। अकर्मकधातुः इत्युक्ते किं? सकर्मकः अकर्मकः, तत्र भेदः कः? अभिराम स्मरति, जानाति वा? न स्मरति, अस्तु। मणिकण्ठ, भवान् न जानाति वा? अकर्मकः धातुः इत्युक्ते किम्? न जानामि। न जानाति। ऋषभ? Has the object in the sentence? कर्मपदं न भवति। अकर्मकः धातु, सो तत्रैव अस्ति। कर्मकः कर्मकः कर्म इत्युक्ते विरुद्धं, विरुद्धार्थक अर्थं ददाति इति अर्थः। विरुद्धः अर्थः तत्र भवति इति, विरुद्धार्थकः भवति। तर्हि तन्नाम कर्मपदं, तत्र अकर्मकः धातुः, तस्य क्रियापदं वाक्ये भवति। उदाहरणम् अत्र चरति इति। बालकः चरति। बालकः किं चरति? उत्तरं नास्ति। बालकः कुत्र चरति? बालकः गृहे चरति। उत्तरं भवति कुत्र इति। तत्र सप्तमी विभक्ति, कुत्र, गृहे इति भवति। बालकः कदा चरति? 7 चरति, प्रातःकाले चरति, सायंकाले चरति, तद्भवति। किमर्थं चरति? अन्यत् किमपि कार्यं नास्ति, तदर्थं चरति इति भवति। तो इत्युक्ते अन्यानि पदानि तत्र भवन्ति, परन्तु कर्मपदं न भवति तस्मिन् वाक्ये। तथा अस्ति चेत् तस्य क्रियापदस्य धातुः यः भवति, अत्र चरति इति क्रियापदं, तस्य धातुः चर इति धातुः, सः धातुः अकर्मकः इति वदामः। अकर्मकः धातुः इत्युक्ते तस्य क्रियापदं यस्मिन् वाक्ये भवति तस्मिन् वाक्ये कर्मपदं न भवति, इत्युक्ते द्वितीया विभक्त्यन्तं पदं न भवति इति अर्थः। अस्तु वा? तर्हि अकर्मकः क्रिया कर्मपदं न भवति इति। सकर्मकः इत्युक्ते सकर्मकः कर्मपदं भवति इति। उदाहरणं तत्र पठति इति क्रियापदं, पठति। बालकः पठति। बालकः किं पठति? बालकः पुस्तकं पठति। पुस्तकम् इति कर्मपदं। तो पठति इति क्रियापदं, पठ इति धातुः, सः धातुः सकर्मकः इति कृत्वा पठति इति क्रियापदं यस्मिन् वाक्ये भवति तस्मिन् वाक्ये कर्मपदं भवितुम् अर्हति। बालकः पुस्तकं पठति। अवगतं? सकर्मकः अकर्मकः इति। अस्तु वा? इदानीं तद् वदामः। अभिरामः, भवान् वदतु। सकर्मकः धातुः इत्युक्ते किम्? अकर्मकः धातुः इत्युक्ते किम्? इत्युक्ते कर्मपदम् अस्ति वाक्ये। वाक्ये वाक्ये कर्मपदं भवति इति अर्थः। क्रियापदम् अस्ति चेत् तत् वाक्ये कर्मपदं नास्ति, तस्मिन् वाक्ये कर्मपदं न भवति। मणिकण्ठ, भवान् वदतु। सकर्मकः धातुः इत्युक्ते किम्? अकर्मकः धातुः इत्युक्ते किम्? सकर्मकः धातुः कर्मपदम् अस्ति। अकर्मकः धातुः कर्मपदं नास्ति।
सो भवान् तथा वदति चेत् सम्यक् एव, परन्तु अर्थः भिन्नः भवति। सकर्मक धातुः इत्युक्ते the phrase सकर्मक धातु is not कर्मपदम् इति भवति, यथा भवान् उक्तवान्। तदर्थं किं वक्तव्यं? सकर्मक धातोः, धातुः धातोः षष्ठी विभक्ति, धातोः क्रियापदं यस्मिन् वाक्ये भवति तस्मिन् वाक्ये कर्मपदं भवति सकर्मक धातुः। अकर्मक धातोः क्रियापदं यस्मिन् वाक्ये भवति तस्मिन् वाक्ये कर्मपदं न भवति इति। अवगतम्? So basically, if you want to translate, you need to, whatever is saying, a sentence that has got a verb derived from an akarmaka dhatu will have a karmapadam. Sorry, will not have a karmapadam, or cannot have a karmapadam actually. Not will not, cannot have a karmapadam. On the other hand, a sentence that has a verb derived from a sakarmaka dhatu will have a karmapadam. Or can have a karmapadam. Sorry, the better word is can have, not will have. I mean, there's no requirement that a karmapadam be there. Saha pathati is also a sentence. Saha pustakam pathati iti vaktum shaknumah, chinta nasti, parantu avashyakam iti nasti. Avagatam? ऋषभ भवान् वदतु, सकर्मकः धातुः इत्युक्ते किम्, अकर्मकः धातुः इत्युक्ते किम्? सकर्मकः धातोः धातोः क्रियापदं क्रियापदं यस्मिन् वाक्ये अस्ति तस्मिन् वाक्ये कर्मपदं भवति। अकर्मकः धातुः, so should I repeat for sakarmakah? Yeah, sakarmakah. Sakarmakah dhatu kriyapadam yasmin vakye asti tasmin vakye karmapadam bhavati. Bhavati, satyam. Atho bhavitum arhati. That's a better way to say. Bhavitum arhati means it can be there. Tatha. Akarmaka dhatu? Akarmakah dhatu kriyapadam yasmin vakye asti tasmin vakye karmapadam nasti. Karmapadam bhavitum na arhati. Bhavitum na arhati. So, and also you cannot say sakarmakah dhatoho, akarmakah dhatoho. It will be wrong. What we have to say, if you want to split the two one, tat ekameva padam. Sakarmaka dhatuhu iti samasta padam. Sakarmaka dhatoho iti vaktavyam. Yadi split karoti, tatra sakarmakah dhatoho iti na vaktum shaknumah. Kimartham? Sakarmakah iti visheshanam bhavati. Dhatoho iti षष्ठी विभक्ति, सकर्मकः इति का विभक्तिः? प्रथमा विभक्ति। हाँ, ऑफ किला, एकं तु प्रथमा विभक्ति, अपरं षष्ठी विभक्ति। तत्र किं वक्तव्यं? सकर्मकस्य धातोः इति वक्तव्यम्, अथवा सकर्मक धातोः इति एकमेव पदं षष्ठी विभक्ति। अस्तु ऋषभ, अवगतम्? आम्। अस्तु, सम्यक्। तर्हि एवमेव भवन्तः अपि कः आरम्भं कृतवान् आसीत्? मणिकण्ठः वा? मणिकण्ठः आरम्भं कृतवान्। तर्हि भवान् वाक्यम् उक्त्वा समापयतु। भवानेव आरम्भं कृतवान् वा वाक्यं? राममन्दिरे म्यूजियम् अपि अस्ति। राममन्दिरे म्यूजियम् अपि अस्ति। म्यूजियम् अपि अस्ति। अस्तु, म्यूजियम् नाम किम्? म्यूजियम् मध्ये किं भवति? मूर्ति, हाँ, मूर्तिः, मूर्तयः भवन्ति। केवलं मूर्तयः एव भवन्ति वा, अन्यत् किमपि न भवति वा? हाँ, तत्र किं वदामः? वस्तुसङ्ग्रहालयः इति भवति। अस्तु वा? वस्तु इत्युक्ते एनिथिङ्ग्,
थिंग तत्र संग्रहालय इत्युक्ते संग्रहः भवति आलयः आलयः इत्युक्ते ए प्लेस इति अर्थः वस्तु संग्रहालयः इति एकमेव पदम् अस्तु वा अथवा वस्तूनां संग्रहालयः इति अनन्तरं तत्रापि वयं वक्तुं शक्नुमः कानि वस्तूनि रामायण सम्बद्धानि सम्बद्धानि वस्तूनि इति इत्युक्ते रामायणम् अस्ति रामायणे तु बहु अस्ति तत् रामायणे तत्र उल्लिखितानि एतद् भवति तत् सम्बद्धानि वस्तूनि इत्युक्ते उदाहरणं रामस्य विग्रहः उदाहरणम् अथवा कुत्रचित् केनचित् तत्र मिथिला इति स्थानं तत्र किमपि आर्कियालजिकल् एविडेन्स् प्राप्तवन्तः तद् भवितुमर्हति तत् सर्वं रामायणस्य तथा वक्तुं शक्यते वस्तुसङ्ग्रहालयः इत्युक्ते म्यूसियं भवति इदानीं यथा वयं पूर्वं कृतवन्तः वयम् एकं तत्र श्लोकं स्वीकुर्मः स्वीकृत्य तत्र किं वदामः तस्य अन्वयरचना कथं भवति इति चिन्तयामः पूर्वं रामायणविषये वयं द्वित्रान् श्लोकान् कृतवन्तः तद् तानि कानि एकं पश्यामः एतत्तु भिन्नं तपस्वाध्यायनिरतं वयं कृतवन्तः किल तद् गतसप्ताहे वा पूर्वतनसप्ताहे वा कदा आसीत् गतसप्ताहे तदासीत् वा आम् अनन्तरं तत्र इतोपि एकं कृतं किल तत्र रामस्य जन्मविषये वयं कृतवन्तः वा न कृतवन्तः न कृतवन्तः अस्तु तर्हि तदेव कुर्मः अद्य सो भवन्तः तद् लिखन्तु अहं वदामि अस्तु वा श्लोकं वदामि तत्र ऋष्यशृङ्गः तो सः दशरथः एकं यागं सः करोति दशरथः तस्य सन्तानं नास्ति सन्तानहीनः इत्युक्ते पुत्रः वा पुत्री वा नास्ति तस्य कस्य दशरथस्य तर्हि सः किं करोति राजा किल तदनन्तरं मम अनन्तरं कः पालयेत् राज्यं तदर्थमेव सः किं करोति तस्य गुरुः भवति वसिष्ठः वदति भवान् पुत्रकामेष्ठि यज्ञं करोतु पुत्रेष्ठि यज्ञं वा तत्र नाम भवति तत् करोतु तो पुत्र इष्ठि इत्युक्ते तद् पुत्रः भवतु इति इच्छया यज्ञं करोतु तेन देवाः प्रीताः भूत्वा तत्र भवान् यदि इच्छति तद् वररूपेण दद्युः इति वसिष्ठः दशरथं वदति वसिष्ठः अपि किं करोति क्षम्यतां दशरथः किं करोति ऋष्यशृङ्गः इति कश्चित् ऋषिः ऋष्यशृङ्गः इति सः तु महाज्ञानी कः ऋष्यशृङ्गः वैदिकः इत्युक्ते वेदविषये पारङ्गतः सः यज्ञयागादिविषये तस्य ज्ञानम् अधिकम् आसीत् ऋष्यशृङ्गम् आह्वयति तं प्रार्थयति हे मुने भवान् पुत्रेष्टि यागं यज्ञं यथा अहं करोमि तथा मया कारयतु अहं तत्र सन्तानं प्राप्तुम् इच्छामि इति दशरथः ऋष्यशृङ्गं प्रार्थयति तदनुगुणं ऋष्यशृङ्गः पुत्रकामेष्टि यज्ञं कारयति अनन्तरं यज्ञे कश्चित् देवांशसम्भूतः कश्चित् पुरुषः आगच्छति
सः आगत्य दशरथाय यज्ञस्य समाप्ति समये तत्र एकं पात्रं ददाति। तत्र यत्र पायसमस्ति, दिव्यं पायसं तत्र सः तद् स्वीकरोति प्रसादरूपेण। So we need to understand. Okay, what is this? Dasharatha does some yajna, and we are saying that somebody came from the heavens and then gave him payasa. How is it possible? So we need to look at Ramayana in two ways. One, Ramayana as a itihasa, I mean, as a, for example, Sri Ram. Poetic work, literary work इत्युक्ते किम्? ಮತ್ತೆ पुनः गतं। श्रूयते वा? श्रूयते? आम्। I think AT&T problem. इदानीम् अस्ति, इदानीम् आगतं पुनः। हरि ओम्, श्रूयते वा इदानीम्? आम्। इदानीं श्रूयते। गच्छति आगच्छति। अस्तु, भवतु नाम। So तर्हि तत्र if you look at Ramayanam as a literary work इत्युक्ते किम्? What do you understand by when I say literary work? Yeah, work of literature, meaning what? A poet, right? No, Niti is different. What does a poet do? I mean, if, for example, if I know, remember I told you in tapasvadhyaya niratam, tatra kim uktavan? Tapasvadhyaya niratam, tapasvi vagvidam varam, naradam paripapracha, valmiki munipungavam iti shlokaha tatra. तस्य सामान्य अर्थः कः? वाल्मीकिः नारदं पृष्टवान् इत्येव अर्थः तत्र, अन्यत् किमपि नास्ति। वाल्मीकिः नारदं पृष्टवान् इति ओन्ली पदत्रयमेव तत्र मुख्यम्, अन्यत् किमपि नास्ति। परन्तु if we write something, we would write like that. Oh, there was a rishi called Valmiki, and Narada came there, and Valmiki asked Narada. That is what we would write. But Valmiki is not we. He is a poet. What does a poet do? He embellishes, basically. I mean, it's a literature, right? So, for example, Shakespeare. How does Shakespeare write? You know, right? He adds things and he makes it interesting, right? Kind of thing. So many times what happens is, in such literary works, you need to take, sometimes it could have a different meaning to what. When they say that a Divya Purushaha came in the fire of Yajna and gave Divyam Payasam to Dasharatha, what it means is Dasharatha did Sankalpa and did whatever that he needs to do. And probably, there was, right? Remember, these days also, many couples find difficulty in having a child, for example, for various reasons, biological reasons. And we know that some of the modern medicine, for example, can alleviate some of those problems with certain, procedures or medicine and kind of thing, right? So similar to that, in those days, for example, maybe Dasharatha had some issues, for example, and maybe doing this yajna that time, Rishyashunga, for example, he had Ayurvedic knowledge, for example, herbs and other things. Probably he created something, a potion, where it was like a yajna means he must have undergone the treatment, for example, over a time of period. And over that, probably he got
he got some solution for that. And then eventually he was able to, he and his wives were able to get children, for example. So that could be the thing. And he cannot be Valmiki. He has, the same time, he's already created this long, big book. And if he keeps on explaining what medicine, how long was the treatment, other thing, it may take some time. At the same time, people may not read it. He wants to make it interesting, right? For example, why do you read Harry Potter? It's interesting. Tat kartu etadusham saha yojayati. Tavadev. So that's the other way of looking at it. One is, we Hindus, we have a belief that Ramayana really happened, which is true. And that is, Rama to us is basically a god-like figure. And it is his story, and that's how we believe it, for example. The other way of looking at it is, it's a piece of literature, literary work, and Valmiki being a poet, he's basically, as Rishabh talked about, metaphorically explaining things, all those things, right? Figures of speech, for example. So he's a poet, right? He has to add those things. Otherwise, they don't make interesting reading. Interested reading. What do you say in English? Interesting reading or interested reading? Interesting reading, right? Okay. So it won't happen like that. Tadarthameva tadasti. So bhavatu nama. So atra दशरथाय दत्वा भवतः पत्नीभ्यः एतत् पायसं पाययतु इति वदति. अनन्तरं गिव् इट् टु देम्, लेट् देम् ड्रिङ्क् इति. सो सः किं करोति, ततः अर्धभागं कौसल्यायाः ददाति, अर्धभागं कैकेय्याः कृते ददाति. कौसल्य किं करोति, ततः अर्धभागं सुमित्रायाः कृते यमलौ नाम ट्विन्स्. तत् लक्ष्मणः शत्रुघ्नः च भवति. सो इदानीं रामस्य जन्म यदभवत् मूलश्लोकः वाल्मीकि तत्र वदति. लिखन्तु कृपया, टेक् पेपर् एण्ड् पेन्. तदेव प्रायः सम्यक्. तदपि अनफॉर्चुनेटली 8 प्रोवैडर्स्. अस्तु, श्रूयते वा? आम्. ततो यज्ञे समाप्ते तु, लिखितवन्तः? ततो यज्ञे समाप्ते तु ऋतूनां षट् समत्ययुः. ततो यज्ञे समाप्ते तु ऋतूनां षट् समत्ययुः. नक्षत्रेदिति दैवत्ये. नक्षत्रेदिति दैवत्ये स्वोच्च संस्थेषु पंचसु.
सोच्च संस्थेषु एकमेव पदं पञ्चसु। पुनः वदामि ततश्च द्वादशे मासे क्षम्यतां ततो यज्ञे समाप्ते तु ऋतूनां षट् समत्ययुः। ततश्च द्वादशे क्षम्यताम् I think I made a mistake. पुनः वदामि ततो यज्ञे समाप्ते तु ऋतूनां षट् समत्ययुः इति प्रथमार्धः। द्वितीयार्धः ततश्च द्वादशे मासे चैत्रे नावमिके तिथौ नक्षत्रेदिति दैवत्ये ओके पुनः वदामि प्रथमार्धः अत्र तु गोइंग टू रीड 4 श्लोकास् वन बाय वन। प्रथमश्लोकः किम् अस्ति? मासे ततश्च द्वादशे मासे चैत्रे नावमिके तिथौ इति भवति। तद् प्रथमश्लोकः। अस्तु वा? अवगतम्? Can you repeat again? We did not hear the last one. Okay. ततो यज्ञे समाप्ते तु एकक्षणं तत्र अहं फोन द्वारा आगच्छामि। एकक्षणं तिष्ठतु, तेन अट्लीस्ट फोन मे वर्क होपफुली। तत्र कीपैड 346 248 7799 Enter your participant ID followed by pound. Otherwise, just press pound to continue. You are in the meeting now. There are 2 participants in the meeting. This meeting is being recorded. श्रूयते वा इदानीं? हरि ओम्, श्रूयते वा? आम्। पुनः वदामि ततो यज्ञे समाप्ते तु ऋतूनां षट् समत्ययुः। श्रूयते वा? ऋतूनां पुनः वदतु। वयं श्रोतुं न शक्नुमः।
इदानीं श्रूयते वा? अस्तु, पश्यामः। ततो यज्ञे समाप्ते तु ऋतूनां षट् समत्ययुः ततश्च द्वादशे मासे चैत्रे नावमिके तिथौ इति प्रथमश्लोकः। अस्तु वा? द्वितीयश्लोकः नक्षत्रेदिति दैवत्ये नक्षत्रेदिति दैवत्ये त्वोच्च संस्थेषु पंचसु त्वोच्च संस्थेषु पंचसु। पुनः वदामि। नक्षत्रेदिति दैवत्ये नक्षत्रे दिति अदिति अदिति इति अस्ति किल, तत्र अकारः गच्छति सन्धि भवति, तदर्थमेव नक्षत्रेदिति दैवत्ये स्वोच्च संस्थेषु पंचसु ग्रहेषु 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 कर्कटे लग्ने ग्रहेषु कर्कटे लग्ने वाक् वाक्पताविन्दुना सह वाक्पताविन्दुना सह वाक्पताविन्दुना पताविन्दुना पतावि वि वकारः वा वावि पताविन्दुना सह। पुनः वदामि। नक्षत्रेदिति दैवत्ये स्वोच्च संस्थेषु पंचसु ग्रहेषु कर्कटे लग्ने वाक्पताविन्दुना सह वाक्पताविन्दुना सह। अनन्तरं किं भवति? प्रोद्यमाने जगन्नाथं प्रोद्यमाने जगन्नाथं सर्वलोकनमस्कृतं सर्वलोकनमस्कृतं कौसल्या जनयद रामं कौसल्या जनयद रामं दिव्यलक्षणसंयुतं दिव्यलक्षणसंयुतं। पुनः सः श्लोकः प्रोद्यमाने जगन्नाथं सर्वलोकनमस्कृतं कौसल्या जनयद रामं दिव्यलक्षणसंयुतं। अन्तिमः श्लोकः तत् पर्याप्तं। कौसल्या जनयद रामं दिव्यलक्षणसंयुतं तत् पर्याप्तं। पुनः वदामि। ततश्च ततो यज्ञे समाप्ते तु ऋतूनां षट् समत्ययुः ततश्च द्वादशे मासे चैत्रे नावमिके तिथौ नक्षत्रेदिति दैवत्ये स्वोच्च संस्थेषु पंचसु ग्रहेषु कर्कटे लग्ने वाक्पताविन्दुना सह प्रोद्यमाने जगन्नाथं सर्वलोकनमस्कृतं कौसल्या जनयद रामं दिव्यलक्षणसंयुतं दिव्यलक्षणसंयुतम् इति श्लोकत्रयम् अहम् उक्तवान्। इदानीं तत्र श्लोकाः कथं भवन्ति इति एकवारं वयं पश्यामः। अहं किं करोमि, भवतां कृते तत्र एतस्य किमर्थमित्युक्ते समयः नास्ति मम, समयः इत्युक्ते तदर्थमेव अहम् एतद् पिक्चर् स्वीकृत्य प्रेषयामि भवतां कृते। अस्तु वा? ततः भवन्तः पश्यन्तु। ततो यज्ञे अत्र अस्ति। अस्तु, प्रेषयामि। इदानीं भवन्तः तत्र कुत्र अस्ति भवतां अड्वान्स्ड् अत्र अस्ति। इयम् एतत् कुर्मः, अनन्तरम् एतत् कुर्मः, एतत् कुर्मः। अस्तु,
अस्तु अहं प्रेषितवान् भवतां कृते। अत्र अहं तद् दर्शयामि अपि। अस्तु इदानीम् अत्रापि दर्शयामि अस्माकं द्रष्टुं शक्नुवन्ति वा? able to see it? ततो यज्ञे समाप्ते तु ऋतूनां षट्समत्ययुः ततश्च द्वादशे मासे चैत्रे नावमिके तिथौ इति प्रथमश्लोकः। अष्टमः श्लोकः तस्मिन् सर्गे। अनन्तरश्लोकः नक्षत्रेदिति दैवत्ये स्वोच्च संस्थेषु पञ्चसु ग्रहेषु कर्कटे लग्ने वाक्पताविन्दुना सह इति तत्र नवमः श्लोकः। प्रोद्यमाने जगन्नाथं सर्वलोकनमस्कृतं कौसल्या जनयद रामं दिव्यलक्षणसंयुतम् इति दशमः श्लोकः। अष्टमः श्लोकः, नवमः श्लोकः, दशमः श्लोकः। कृपया सेल्फ एवाल्युएट कुर्वन्तु, कृत्वा वदन्तु भवतां कुत्र भवतां दोषः जातः इति। अस्तु वा? एतद् शेर् स्टाप् करोमि वा आवश्यकं वा? अनशेर् करोमि वा अथवा शेरिङ्ग् आवश्यकं वा इतोपि? आवश्यकम्? अस्तु। अभिराम अभवत् वा मौल्याङ्कनम्? अस्तु। मणिकण्ठः अभवत् मौल्याङ्कनम्? अस्तु। ऋषभ? अस्तु, तर्हि अंशे करोमि। तत्र कति अङ्काः भवतः? -3.1। उत्तमं। सो श्लोकत्रयं ओन्लि 3 मिस्टेक्स्। उत्तमं। मणिकण्ठ कति? अहं न समाप्तवान्। इत्युक्ते लेखनं न समाप्तवान् अथवा मौल्याङ्कनं न समाप्तवान्? रैटिङ्ग् द श्लोक हेडिङ्ग्? Right. I finished writing, but only after you showed it. अस्तु अस्तु, चिन्ता नास्ति। ऋषभ? I finished the correcting, so -2. -2. Wow. I'm really impressed. किमर्थम् इत्युक्ते with all that Wi-Fi issues and other things going back and forth,
you were able to, that's good. 2 or 3 mistakes itukte, just 1 mistake per shloka. That's not too bad. Uttamam. Tarhi artah kaha iti kinchit pashamah. Tata प्रथमं पदच्छेदं कुर्मः. प्रथमश्लोकस्य पदच्छेदः कथं ततो यज्ञे समाप्तेतु इति भवति. ततो यज्ञे तत्र विसर्गसन्धिः अस्ति. ततः इति अर्थः. ततः यज्ञे समाप्ते तु इति भवति. अस्तु वा? सो प्रथमपादः ततः इत्युक्ते किं? सः आगच्छति, दिव्यपायसं ददाति, दशरथाय वदति, दशरथं वदति, हे भवतः पत्नीभ्यः ददातु इति. दशरथः अपि तत् करोति. कालानुक्रमेण ताः गर्भवत्यः, दे बिकम् प्रेग्नेण्ट्. तदनन्तरं किं भवति? ततः यज्ञे समाप्ते इत्युक्ते यज्ञस्य समाप्तिः अभवत् किल. यज्ञे समाप्ते तु किं जातं? ऋतूनां षट् समत्ययुः इत्युक्ते किम्? ऋतूनाम् इत्युक्ते किम्? ऋतुः इत्युक्ते किम्? मासद्वयम् इति अर्थः. मासद्वयं तथा षट् ऋतवः इत्युक्ते किम्? हाउ मेनी मंथ्स? 12 months. So Rama, normally all of us, were born around 9 months. 9 months of bearing, usually. Sometimes early, maybe some of us may be born when they were just 7 months in mother's womb. Kind of a what was it called? Premature birth could have been there. Sometimes up to 9 months. But usually 8.5 to 9 months is kind of average. But in Rama's case, according to Valmiki and other records, he was born by Kausalya for 12 months. Okay, longer than anybody else actually. Usually. So, say vadanti rutunam shat samatyayuhu, shat season. Parantu tatra samatyayuhu itukte atitaha iti. Remember, atitam iti ekam padam प्रायः भवन्तः जानन्ति. समयः अतीतः इत्युक्ते टाइम हैज elapsed इति अर्थः. तथा समयः अतीतः. उदाहरणं, when you guys let's say your project is due Friday night and if you submit Saturday morning, what does your professor say? समयः अतीतः. You won't get any points किल. अतीतः इति. समयः अतीतः इति. अत्र तु समत्ययुः. अत्ययुः इत्युक्ते अति अयुः गतम् इति अर्थः. अतीतः इति अर्थः. So after end of the yajna, 6 seasons, that means 12 months have gone by. तदा किं भवति? ततश्च द्वादशे मासे. So basically द्वादशे मासे means in the 12th month iti artha. So not doesn't mean that 12 months have elapsed. It could be 11 months have elapsed and the 12th month has just started, for example, maybe a few days for udharanam. Okay, he doesn't say exactly which day, because nobody knows conception, right? We're talking about from the yajna. So yajna means what? He has come and given the paisa, okay, and they have to go and drink it. And there could be certain things that could be happening, right? So many other things, right? You don't conceive right away. So, itukte, that time has elapsed. So, Rama could have born even 9 months also, because Kausalya could have conceived him 3 months after the yajna. Anyway, so atra kimasti dvadashe maase, 12th month after the end of the yajna. Tatasya dvadashe maase chaitre. चैत्रः इत्युक्ते किं? चैत्रमासः इत्युक्ते किं? So the first month is called Chaitra. Chaitramaase. Chaitre navamike tithau. Navamike itukte 9th. Tithau means day. 9th day of that particular lunar calendar. Chaitramasa. So dvadashe maase navamike tithau
nakshatre diti daivatye. So tatra, you know that in our Hindu calendar system, every day we talk about, that's why it's called Panchangam. There are 5 elements, components are there. Panchanga. One is tatra dinam iti bhavati. Udaharanam somvasarah, budhavasara tatha. Dvitiyam bhavati, titihi iti bhavati. Titihi itukte prathama titihi, dvitiya titihi, ekadashi titihi tatha bhavati. Trutiyam bhavati yogaha iti. Chaturtham bhavati karnaha iti. Panchamam bhavati, panchamaha amshaha bhavati, nakshatram iti bhavati. So basically, there are so many stars are there, right? Which particular star is counted on that particular day iti bhavati. Tatra. Kimatumukte, moon is going around the earth, right? That is true. But when we are looking at the moon from the earth's perspective, the moon is going from one star to the other star in the skies. And those stars are named as the days, basically. So here, there's a nakshatram called Punarvasu. And when the nakshatram is Punarvasu, and that is called Aditi Daivatye. Why do we call Aditi Daivatye? I'll talk about another day, because there's no time here today. So when the nakshatram is Punarvasu, Socha Samstheshu Panchasu. At the same time, 5 of the planets were in their high positions, according to the Panchanga system. So in the Graheshu Chastikala, and there's something called Lagna. So Lagna means how these particular, as per the Jyotish Shastram in Hindu system, Karkate Lagna. There's something called Lagna means Karkata. That means that is kind of an occurrence. It's basically occurrence means depending upon the planetary positions, they would call different types of Lagna. And when Rama was born, it was Karkata Lagna. So when Karkata Lagna, Vak Patau Induna Saha. Vak Patihi itukte Bruhaspatihi. Tatra. The planet Jupiter, right? Guru iti vadamaha. And that one, and Indukte. So when you look at remember sometimes the Jupiter and the moon will be together next to each other. Even these days also we do it, right? That particular day when Rama was born, the planet Jupiter and moon were close together. Okay? Induna Saha Prodhyamane. So when he was about to rise, for example, the moon about to rise early in the morning, that time Jagannatham means Bhagavantam Vishnum, Sarvaloka Namaskrutam, Jagannatham, Kausalya Ajanayat itukte gave birth iti arthaha. Janayati Ajanayat iti Ranglakaraha. Ajanayat Ramam Divya Lakshana Sanyutam. So basically, why I wanted to cover these shlokas means Valmiki gives the exact the planetary positions when Rama was born actually. And in fact, the same, the information is also available in other, not just Ramayanam, but in other Puranas and other works of literature too. So using that information also in the Supreme Court, they talked about when Rama could have been born, for example. So sometimes we say that Hindu, records, for example, do not specifically talk about a particular year and other things, but they do talk about planetary positions. And all these planetary positions are very unique on a particular day, for example. They won't coincide, they might coincide a number of years later on, but it will be a very particular positions they will occupy in a particular day. That's what I wanted to mention, okay? So these 3 shlokas, Tatra Ramasya Janma
कदा अभवत्, कस्मिन् सन्दर्भे अभवत् इति वाल्मीकिः अत्र सूचयति। अस्तु वा? अहम् एतान् श्लोकान् पुनः भवतां कृते लिखित्वा प्रेषयामि। भवन्तः तत्र तावत् कष्टं नास्ति। अत्र क्रियापदं किं भवति? ओन्लि वन् एकमेव क्रियापदं। किं क्रियापदं जानन्ति भवन्तः? इदानीमेव उक्तवान् अहं। किं क्रियापदं? No. It's in the third shloka, final shloka. Kausalya ajanayat. Ajanayat. Langlakarah. Ajanayat iti kriyapadam. Ajanayat iti gave birth iti artha. Tatra. Ajanayat. Ka ajanayat? Uttaram kim? Kausalya ajanayat. Kausalya kam ajanayat? No. Ajanayat. Ka ajanayat? Kausalya ajanayat. Okay. Who gave birth? Kausalya. Kausalya ajanayat. Kausalya kam ajanayat? Kausalya Ramam ajanayat. Iti tatra. Only 3 words are important there. Everything else is, as I say, masala. Masala itukte, she is a poet. She has to explain everything, right? Tadarthamena saha vadati, kada janma bhavat, tato yajne samapte tu, ऋतूनां षट् समत्ययुः ततश्च द्वादशे मासे चैत्रे नावमिके तिथौ. The 9th day in the month of Chaitra, after 12 months have elapsed from the end of the yajna, nakshatre aditi daivatye, aditi daivatye iti bhavati. Right now we'll just take it literally as punarvasu nakshatram. Punarvasu nakshatre socha samsteshu panchasu graheshu. 5 of the planetary positions, as per the planetary positions, they are in their highest positions, and in the lagna called Karkata, and when the Jupiter Guru Graha is along with the moon, it's rising. When it's rising in the morning, that time Kausalya ajanayat Ramam. Kidrusham Ramam? Jagannatham Sarvaloka Namaskrutam Divya Lakshana Samyutam. All these things are adjectives. Divya Lakshana. So Divya Lakshanam Nama, almost like a Deva. Divya Lakshana Samyutam Sarvaloka Namaskrutam Jagannatham ajanayat. Iti bhavati. To samapayamaha. Sarve bhavantu sukhinah. Sarve santu niramayah. सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्. ओम शांति शांति शांति. श्रीराम जय जय राम. क्षम्यताम्, अद्य एतद् अभवत्, किं वदामि, some Wi-Fi issue, maybe my computer related thing. Next week we will again meet. अस्तु वा? तर्हि कृपया भवन्तः अपि यदि शक्यते राममन्दिरस्य एतद् पश्यन्तु. अहं तत्सर्वम् अस्माकं गणे अपि योजयामि. अस्तु वा? फोटो स्वीकृत्य वयं विरमामः. भवानपि आगच्छतु अभिराम. विल् टेक् आल् द 4 of us पिक्चर्. सर्वे पश्यन्तु. अस्तु, सम्यक्. तर्हि मिलामः. शुभरात्रिः.